ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। श्रीमन्नारायणीयं दशकं 12 श्लोका 6। तं ते निनादम् उपकर्ण्य तं ते निदानम् उपकर्ण्य तं ते निदानम् उपकर्ण्य तं ते निदानमुपकर्ण्य तं ते निदानमुपकर्ण्य जनः तपः स्थाः जनः तपः स्थाः जनस्तपस्थाः जनस्तपःस्थाः तं ते निनादमुपकर्ण्य तं ते निनादमुपकर्ण्य जनस्तपःस्थाः जनस्तपःस्थाः तं ते निनादमुपकर्ण्य जनस्तपःस्थाः तं ते निनादमुपकर्ण्य जनस्तपःस्थाः सत्यस्थिताः सत्यस्थिताः च सत्यस्थिताः च सत्यस्थिताः च सत्यस्थिताश्च सत्यस्थिताश्च मुनयः नुनुवुः भवन्तम् मुनयः नुनुवुः भवन्तम् मुनयो नुनुवुर्भवन्तम् मुनयो नुनुवुर्भवन्तम् सत्यस्थिताश्च सत्यस्थिताश्च मुनयो नुनुवुर्भवन्तम् मुनयो नुनुवुर्भवन्तम् सत्यस्थिताश्च मुनयो नुनुवुर्भवन्तम् सत्यस्थिताश्च मुनयो नुनुवुर्भवन्तम् तं ते निनादमुपकर्ण्य जनस्तपस्थाः सत्यस्थिताश्च मुनयो नुनुवुर्भवन्तम् तं ते निनादमुपकर्ण्य जनस्तपस्थाः सत्यस्थिताश्च मुनयो नुनुवुर्भवन्तम् तत् स्तोत्र हर्षुलमनाः तत् स्तोत्र हर्षुलमनाः तत् स्तोत्र हर्षुलमनाः तत् स्तोत्र हर्षुलमनाः परिणद्य भूयः तत् स्तोत्र हर्षुलमनाः परिणद्य भूयः तत् स्तोत्र हर्षुलमनाः परिणद्य भूयः तोयाशयं विपुलमूर्तिः तोयाशयं विपुलमूर्तिः अवातरः अवातरस्त्वं तोयाशयं विपुलमूर्तिरवातरस्त्वं तत् स्तोत्र हर्षुलमनाः परिणद्य भूयः तोयाशयं विपुलमूर्तिरवातरस्त्वं तत् स्तोत्र हर्षुलमनाः परिणद्य भूयः तोयाशयं विपुलमूर्तिरवातरस्त्वं तं ते निनादमुपकर्ण्य जनस्तपस्थाः सत्यस्थिताश्च मुनयो नुनुवुर्भवन्तम् तं ते निनादमुपकर्ण्य जनस्तपस्थाः सत्यस्थिताश्च मुनयो नुनुवुर्भवन्तम् तत् स्तोत्र हर्षुलमनाः परिणद्य भूयः तोयाशयं विपुलमूर्तिरवातरस्त्वं तत्स्तोत्र हर्षुलमनाः परिणद्य भूयः तोयाशयं विपुलमूर्तिरवातरस्त्वं तं ते निनादमुपकर्ण्य जनस्तपस्थाः सत्यस्थिताश्च मुनयो नुनुवुर्भवन्तम् तत् स्तोत्र हर्षुलमनाः परिणद्य भूयः तोयाशयं विपुलमूर्तिरवातरस्त्वं तं ते निनादमुपकर्ण्य जनस्तपस्थाः सत्यस्थिताश्च मुनयो नुनुवुर्भवन्तम् तत् स्तोत्र हर्षुलमनाः परिणद्य भूयः तोयाशयं विपुलमूर्तिरवातरस्त्वं तं ते निनादमुपकर्ण्य जनस्तपस्थाः सत्यस्थिताश्च मुनयो नुनुवुर्भवन्तम् तत्स्तोत्र हर्षुलमनाः परिणद्य भूयः
तोयाशयं विपुलमूर्तिरवातरस्त्वं तं ते निनादमुपकर्ण्य जनस्तपस्थाः सत्यस्थिताश्च मुनयो नुनुवुर्भवन्तम् तत्स्तोत्रहर्षुलमनाः परिणद्य भूयः तोयाशयं विपुलमूर्तिरवातरस्त्वम्